ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अव्ययीभावप्रकरणं पठन्तः स्मः। समासेषु अव्ययीभावसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे तत्र आदौ तावत् अस्माभिः सूत्रं पठितं यावदवधारणे। सूत्रे यद्यपि सूत्रमिदं विगतपाठे एव अस्माभिः आरब्धं, परन्तु गतपाठे तावत् अस्य अर्थविषये अस्माभिः चिन्तनं कृतं। तत्र यत्परिमाणे येषामिति विग्रहे यत्तदेतेभ्यः परिमाणे वुत्प्रत्ययो भवति इति व्याख्यादिषु उक्तं, परन्तु अस्य सूत्रार्थस्तु दृष्टः आसीत्। यत्ता परिच्छेदे गम्ये यावदिति अव्ययं समस्यते इति। यावन्तश्लोकास्तावन्तोच्युतप्रणामाः, यावच्छ्लोकम् अच्युतप्रणामाः इति इदम् एकम् उदाहरणं दृष्टं। ततः अग्रे सूत्रम् अस्माभिः पठितं सुप्रतिना मात्रार्थे इति। तत्र लेशार्थे विद्यमानेन प्रतिना सुबन्तं समस्यते इति तस्य अर्थः दृष्टः। ततः शाकस्य लेशः शाकप्रति इति उदाहरणं साधितं। मात्रार्थे किम् इति अग्रे प्रत्युदाहरणे वृक्षं प्रति विद्योतते विद्युत् इति अत्र लेशार्थः नास्ति इति कृत्वा प्रकृते अयम् अव्ययीभावसमासः अपि न भवति इति पठितं। ततः अक्षशलाकासङ्ख्याः परिण इति सूत्रम् अग्रिमं पठितं। द्यूतव्यवहारे पराजये एव अयं समासः इत्युक्तम्। अर्थस्तु दृष्टः यत् अक्षशलाकासङ्ख्याः परिण समस्यन्ते, सः अव्ययीभावसमासो भवति इति। अक्षेण विपरीतं वृत्तम् अक्षपरि, शलाकापरि, एकपरि इति इमानि उदाहरणानि तत्र अस्माभिः साधितानि। ततः विभाषा इति अधिकारसूत्रं पठितं। तत्र उक्तम् अधिकारोऽयं। तत्र सिद्धान्तः अपि पठितः यत् एतत् सामर्थ्यादेव प्राचीनानाम्, अर्थात् विभाषा इत्यतः प्राक्तनानां सूत्राणाम् इत्यर्थः, नित्यसमासत्वम् इत्युक्तम्। सुप्सुपा इति तु न नित्यसमासः इति इत्यनेन नित्यसमासस्तु अत्र न भवति। अग्रे ततः उक्तम् अव्ययम् इत्यादि समासविधानाज्ञापकात् इति तत्र पठितं, नाम सिद्धान्तः अस्माभिः श्रुतः। ततः सूत्रम् अग्रिमं पठितम् अस्माभिः अपपरिबहिरञ्चवः पञ्चम्या इति। अपपरिबहिरञ्चवः पञ्चम्या समस्यन्ते पञ्चम्यन्तेन समासः भवति, अव्ययीभावसमासः सः भवति। अतः अपविष्णुसंसारः अथवा अपविष्णोः विकल्पेन परिविष्णोः बहिर्वनं बहिर्वनात् इति इमानि उदाहरणानि साधितं। प्राग्वनं प्राग्वनात् इत्यपि साधितं। ततः मर्यादाभिविध्योः इति
सूत्रं पठितम्। एतयोः आङ् नाम मर्यादार्थे अभिविध्यर्थे च आङ् पञ्चम्यन्तेन वा समस्यते सः अव्ययीभावः आमुक्तिसंसारः आमुक्तेः इति उदाहरणद्वयं साधितं। ततः आबालं हरिभक्तिः आबालेभ्यः इत्यपि उदाहरणम् अस्माभिः दृष्टं विकल्पेन। ततः सूत्रमग्रिमं पठितं लक्षणेनाभिप्रती आभिमुख्ये इति। तत्रोक्तम् आभिमुख्यद्योतकौ अभिप्रती चिह्नवाचिना सह प्राग्वत् इति। चिह्नवाचिना सह प्राग्वत् नाम अव्ययीभावसमासः भवति। अतः अभ्यग्निशलभाः पतन्ति अग्निम् अभि इति वा प्रत्यग्निशलभाः पतन्ति अग्निं प्रति इति वा तत्र उदाहरणं भवति इति अस्माभिः तत्र विस्तरेण दृष्टम्। ततः अग्रिमं सूत्रम् अपि अस्माभिः पठितम् अनुर्यत्समय इति। तस्य अर्थः दृष्टः यं पदार्थं समयाद्योत्यते तेन लक्षणभूतेन अनुस्समस्यते सः अव्ययीभावः इति अर्थो दृष्टः। अनुवनमश्निर्गतः इति उदाहरणं दृष्टं। वनस्य समीपं गतः इति च अर्थः तस्य दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। ताः एकवारं पुनः पश्यामः, पठामः। तदाह वनस्य समीपं गत इत्यर्थ इति। वस्तुतो लक्षणीभूतस्य वनस्य समीपं गत इति यावत्। अव्ययं विभक्ति इत्यादिना सिद्धे विभाषार्थमिदं सूत्रम् कथयति। ततश्च वनस्य अनु इति लौकिकविग्रहवाक्यम् उदाहार्यम् नात्र कर्मप्रवचनीयसंज्ञाशङ्क्या वस्तुसतः एव अत्र लक्षणत्वस्य निमित्तत्वाश्रयणात्। लक्षणत्वस्य निमित्तत्वे तु वनमनु इत्येव वाक्यम् उदाहार्यम् इति। एतावान् भागः व्याख्यायाः च अस्माभिः पठितः। एतावान् विशेषः गते पाठे सम्पन्नः। अयं षष्ठः पाठः अव्ययीभावसमासप्रकरणस्य अस्माकं क्रमे सम्पन्नः गतपाठः। अधुना तावत् अव्ययीभावसमासप्रकरणस्य सप्तमः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। सम्यक् तत्र सप्तमस्य अस्य पाठस्य आरम्भे अस्माभिः अग्रिमं सूत्रं पठनीयं वर्तते। तच्च सूत्रं वर्तते एवं यस्य चायामः इति। तत्र यस्य इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। शब्दः कः? यच्छब्दः अर्थात् यद् इति शब्दः। च इति अव्ययं भवति। आयामः इति तु प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति लक्षणेन इत्यनुवर्तते। कुतः? लक्षणेनाभिप्रत्याभिमुख्ये इत्यतः। कथयति अनुरित्यनुवर्त्य आवर्त्य तृतीयया विपरिणम्यते। अनु इत्यस्य नाम तत्र अनुर्लक्षणे इति खलु पठितम् अस्माभिः। तत्र तस्य अनुवर्तनं भवति, परन्तु
किमुक्तम् आवर्त्य तस्य आवर्तनमपि भवति। अनुवृत्तिस्तु अस्ति एव, आवर्तनमपि तस्य भवति। एवं खलु आवर्त्य तृतीयया विपरिणम्यते। तत्र एकं लक्षणेन इत्यत्र सम्बध्यते, नाम वारद्वयं भवति अनुना अनुना इति। तत्र एकस्य सम्बन्धः क्व लक्षणेन इत्यनेन सह। द्वितीयं तु अनुना इत्येतत् यस्य चायामः इत्यनन्तरं सम्बध्यते। यस्य चायामः एतस्मात् अनन्तरं तस्य सम्बन्धो भवति। द्योत्यते इति शेषः। आयामः दैर्घ्यम्, आयामः इत्यस्य कोऽर्थः दैर्घ्यं। तदाह यस्य दैर्घ्यमिति, दैर्घ्यम् अनुना द्योत्यते। मूलसूत्रार्थः द्रष्टव्यः। यस्य दैर्घ्यम् अनुना द्योत्यते, अनु इत्येतद्द्वारा द्योतितं भवति यस्य दैर्घ्यं। सम्यक् कथयति यद्दैर्घ्यसदृशं दैर्घ्यमित्यर्थः। तद् उदाहरणेषु इतोपि स्पष्टी भविष्यति। यस्य दैर्घ्यमनुना द्योत्यते तेन लक्षणभूतेन अणुः समस्यते। तादृशलक्षणभूतेन शब्देन अथवा पदेन अनु इत्येतस्य समासो भवति इति भावः। सोऽव्ययीभावः इत्यपि बोध्यं व्याख्याता कथयन् अस्ति। नाम व्ययीभावः अस्ति सः। कथयति अनुगङ्गम् इति समासः। अनुगङ्गं वाराणसी इत्युक्तं खलु। लौकिकविग्रहवाक्यं दर्शयति। गङ्गायाम् अनु इति, गङ्गायाम् अन्विति। एवं खलु। तत्र अनुगङ्गम् इति सिद्धं खलु। कोऽर्थः नाम तत्र गङ्गाशब्दः यः प्रयुक्तः तेन दैर्घ्यसदृशदैर्घ्यं लक्षितं भवति। तद् वक्ष्यते, अग्रे वक्ष्यते। अनुगङ्गं वाराणसी, वाराणसी नगरस्य अथवा वाराणस्याः दैर्घ्यं गङ्गादैर्घ्यतुल्यं वर्तते इति। इति अर्थः उदाहरणस्य। व्याख्याता यहापि लक्षणत्वं वस्तु सदैव निमित्तं न तु अनुद्योत्यं, यथा गतसूत्रे विचारः कृतः खलु तद्वदत्र अयं विचारः क्रियमाणः अस्ति। अतः न कर्मप्रवचनीयत्वं, कर्मप्रवचनीयत्वमपि अतो न भवति इति। अग्रे कथयति द्योत्यत्वेन अन्वये तु गङ्गाम् अनु इति युक्तम्। एवं खलु। अनुगङ्गम् इत्यत्र गङ्गाशब्देन गङ्गादैर्घ्यसदृशं दैर्घ्यं लक्ष्यते। तदेव अनुद्योत्यं, नाम तदेव अनुना द्योत्यते, नाम प्रकट्यते, प्रकाश्यते इति भावः। तदाह गङ्गादैर्घ्येति मूले सरलतया अर्थः उक्तः खलु। कस्य अनुगङ्गं वाराणसी, नाम अनुगङ्गम् इत्येतस्य अथवा गङ्गायाः अनु इत्येतस्य, यतोहि विकल्पेन खलु समासः। अतः समस्तपदमपि भवति, पक्षे स्वपदविग्रहः अपि भवति गङ्गायाः अनु इति। अतः तत्र उच्यते गङ्गादैर्घ्यसदृशदैर्घ्योपलक्षिता इत्यर्थः। का वाराणसी इत्यर्थः। गङ्गादैर्घ्यसदृशदैर्घ्योपलक्षिता, नाम गङ्गायाः दैर्घ्यं यावदस्ति तस्मिन् स्थाने वाराणसीनगरे, तद्दैर्घ्य
तद्दैर्घ्यम् अपि तावत् दैर्घ्यम् अस्य नगरस्यापि वर्तते। अतः तादृशी एषा वाराणसी वर्तते। गङ्गादैर्घ्यसदृशदैर्घ्योपलक्षिता एषा वाराणसी वर्तते इति अर्थः वर्तते। कस्य? अनुगङ्गं वाराणसी इत्येतस्य, अथवा गङ्गायाः अनु इति विग्रहवाक्यस्य वा, एवं खलु इति अर्थः। सम्यक्। ततः अग्रे अस्मिन् एतत् सूत्रगतः एतावानेव विशेषः भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पश्यामः। अग्रे सूत्रं भवति तिष्ठद्गुप्रभृतीनि च इति। इत्यस्ति। तिष्ठद्गुप्रभृतीनि इति तत्र प्रथमा विभक्तेः बहुवचनान्तं पदं भवति। च इति अव्ययपदं भवति। कथं विग्रहः? तिष्ठत् तिष्ठद्गु प्रभृति येषां तानि तिष्ठद्गु प्रभृतीनि, एवं रीत्या बहुव्रीहि समासः अत्र वक्तव्यः। सम्यक्। च इति अव्ययपदमस्ति एव। तत्र प्राकडारासमासः इत्यतः समासः अव्ययीभावः इति एतस्य च अनुवर्तनं भवति। सम्यक्। कथयति एतानि इति मूले पश्यन्तु। एतानि निपात्यन्ते शब्दस्वरूपाणि इत्यर्थः। नाम इमानि शब्दस्वरूपाणि कानि? तिष्ठद्गुप्रभृतीनि। नाम तानि शब्दस्वरूपाणि येषां प्रथमः शब्दः तिष्ठद्गु इति अस्ति। एवं खलु। इदानीं कानि तानि शब्दस्वरूपाणि येषाम् आरम्भे तिष्ठद्गु इति शब्दः भवति? तदर्थम् अस्माभिः तिष्ठद्गुगणः तिष्ठद्ग्वादिगणः पठनीयः। अतः गणपाठः सकृत् द्रष्टव्यः। अहम् एतस्य गणस्य शब्दान् पठामि, भवन्तः सकृत् शृण्वन्तु अथवा पश्यन्तु भवतां पुस्तकेषु अपि। गणपाठे इदं द्रष्टुं शक्यते। तिष्ठद्गु, बृहद्गु, आयति गवं, ततः खलेबुसं, पूतयवं, पूतमानयवं, संहृतयवं, परमतिष्ठद्गु, बहद्गु, लूनयवं, लूयमानयवं, संहृतयवं, संह्रियमाणयवं, संहतबुसं, संह्रियमाणबुसं। सम्यक्। ततः तत्र समभूमि, समपदाते, सुषमं, विषमं, निःशमं, दुःशमं, अपरसमं, अपरसमम्, आयतिसमं, प्राह्णं, प्ररथं, प्रमृगं, प्रदक्षिणम्, अपरदक्षिणं, सम्प्रति, असम्प्रति, पापसमं, पुण्यसमम् इति कर्मव्यतिहारे इति गणसूत्रमपि एकमुच्यते। इति एवं रीत्या अयं गणः वर्तते कश्चन। अत्र ये शब्दाः ते शब्दाः निपात्यन्ते अव्ययीभावसंज्ञा च एतेषां शब्दानां भवति।
नाम अत्र अव्ययीभावसमासः वर्तते इत्यर्थः। सम्यक्। ततः अग्रे उदाह्रियते, उदाहरणं प्रस्तूयते। तिष्ठन्ति गाव इति मूले पश्यन्तु। तिष्ठन्ति गावः यस्मिन् काले सः तिष्ठद्गु। कः सः कालः? कः कालः? दोहनकालः इत्यर्थः। अयं कालः तिष्ठद्गु वर्तते, एवं खलु? दोहनकालस्य विशेषणम् इदं किं? तिष्ठद्गु इति। परन्तु अव्ययीभावसमासः वर्तते। अव्ययीभावसमासस्य नपुंसकसंज्ञा अपि अस्ति इत्यपि अवधानं कर्तव्यम्। अग्रे कथयति फलितार्थकथनं। कथयति नाम इदं फलितार्थकथनं वर्तते। वस्तुतः अत्र विग्रहः कथं वक्तव्यः? कथयति तिष्ठन्त्यो गावः यस्मिन् काले सः तिष्ठद्गु इत्येव वक्तव्यं। यतोहि तिष्ठद्गु इति भवति। तिष्ठन्तीति तिङन्तेन तु समासः न भवति खलु। अतः फलितार्थकथनम् इदं वर्तते। अर्थः कः भवति नाम उदाहरणस्य अर्थः कः वर्तते तदत्र उक्तं वर्तते इति भावः। एवं खलु। अग्रे कथयति सुप्सुपा इत्यनुवर्तते। एवमस्ति। कथयति दोहनकालः इति नाम तदा गवां शयनोपवेशनयोः अभावात् भावः। नाम दोहनकाले गावः नैव शेरते, शयनं न कुर्वन्ति, न च उपविशन्ति, एवं खलु। अतः अयं तासां कालः दोहनकालः सः तिष्ठद्गुकालः इत्युच्यते। अथवा तिष्ठद्गु भक्षणकालः इत्यपि वक्तुं शक्यते। यतोहि भक्षणसमये अपि प्रायः गावः स्थिताः एव भवन्ति इत्यस्ति। अपरञ्च उदाहरणम् आयती गवम् इति श्रुतं खलु। गणपाठसमये अयं शब्दः अपि श्रुतः खलु। आयती गवं किं कथयति? आयत्यः गावः यस्मिन् काले इति विग्रहः, एवं खलु। आयत्य नाम आगच्छन्त्यः इत्यर्थः। आगच्छन्त्यः सन्ति गावः यस्मिन् काले ते गावः तादृशः अयं कालः आयतीगमं वर्तते। सम्यक्। तर्हि अयं शब्दोऽपि निपात्यते अथवा इदं पदमपि निपात्यते। किम्? आयतीगवं तिष्ठद्गु इति च। किञ्च अन्येपि शब्दाः ये अस्माभिः अस्मिन् गणे पठिताः ते सर्वेपि अत्र निपात्यन्ते इति भावः। सम्यक्। ततः उच्यते इहेति। कथयति इह शत्रादेशः पुंवद्भावविरहः समासान्तश्च निपात्यते। इह नाम क्व? उदाहरणद्वये इत्यर्थः व्याख्याता कथयन्नस्ति। द्वयोः अपि उदाहरणयोः इति भावः। एवं खलु। शत्रादेशः मूले उक्तं खलु। शत्रादेशः पुंवद्भावविरहः, एवं खलु। समासान्तश्च, एवं खलु। क्व समासान्तः तु आयति गवम् इत्यत्र श्रूयते। शत्रादेशः क्व? शत्रादेशः पुंवद्भावविरहः। शत्रादेशः तिष्ठद्गु इत्यत्र शत्रादेशः वर्तते खलु। आयति गवम् इत्यत्रापि आयति इति शत्रन्तं रूपं वर्तते, तिष्ठद् इत्यपि शत्रन्तं रूपं वर्तते।
पुंवदभावविरहः आयति गवम् इत्यत्र पुंवदभावः भवेत्, परन्तु सः अपि अत्र न भवति इति व्याख्याता कथयन्नस्ति। पश्यन्तु एकमेकं विषयं। शत्रादेश इति कथयति। तिष्ठन्त्यः गावः इति आयत्यः गावः इति च प्रथमासमानाधिकरणत्वात् लटश्शदृशानजावत् प्रथमासमानाधिकरण इत्यप्राप्तौ तेन अत्र वस्तुतः शत्रुप्रत्ययः न प्राप्तः भवति। कथं न प्राप्तः भवति नाम अप्रथमासमानाधिकरणत्वमेव तत्र अपेक्षितं भवति। तत्सूत्रं यदा अस्माभिः विस्तरेण पठिष्यते तदा ज्ञास्यते। सम्यक्। अतः कथयति इति अप्राप्तौ तन्निपातनमिति भावः। तस्य निपातनम् अत्र क्रियते शत्रुप्रत्ययस्य। नाम शत्रुप्रत्ययविधायकं यत् सूत्रं वर्तते तेन सूत्रेण अत्र सम्प्राप्तिः नास्ति शत्रुप्रत्ययस्य, तथापि प्रकृते गणे निपातनसामर्थ्यात् प्रकृते शत्रुप्रत्ययो भवति इति भावः। सम्यक्। अग्रे उच्यते पुंवद्भावेति पुंवद्भावविरहः कथयति तिष्ठन्ति शब्दस्य इव आयति शब्दस्यापि स्त्रियाः पुंवद्भावितपुंसकादनूं स्त्रियामपूर्णी प्रियादिषु सूत्रं पठिष्यते अग्रे। इति पुंवत्वस्य प्राप्तौ तदभावः निपात्यते इति भावः। तस्य अभावः निपात्यते। सम्यक्। समासान्तश्चेति क्व नाम कस्मिन् शब्दे तिष्ठतु इत्यत्र वा आयति गवम् इत्यत्र वा इति चेत् कथयति आयति गो शब्दस्य टच् समासान्तः निपात्यते। तत्पुरुषः एव गोशब्दस्य टज् विधेरिति भावः। तत्पुरुषे एव तत्पुरुषे एव गोशब्दस्य टच् प्रत्ययः भवति। परन्तु अयं तु तत्र तत्पुरुषः नास्ति, अव्ययीभावः वर्तते। तथापि निपातनवशात् अत्र समासान्तः अवगन्तव्यः। कथयति समासान्तश्चेति चकारात् अव्ययीभावश्च निपात्यते इति ज्ञेयं। नाम अव्ययीभावसंज्ञा अपि एतेषां भवति इति कथयति। तथा च तिष्ठद्गोशब्दस्य ह्रस्वनपुंसकत्वम् अव्ययत्वात् सुपो लुक् ओकारस्य उ इति भवति। एचिघ्रस्वादेशे इति शास्त्रं पुरस्कृत्य इत्यर्थः। एवं खलु। आयतिगवशब्दात् तु नाव्ययीभावादतों तु पञ्चम्याः इति अम्भावः इत्यादि फलति। नाम अदन्तत्वं वर्तते खलु। अतः नाव्ययीभावादतों तु पञ्चम्याः इत्यस्य प्रवृत्तिः तत्र भवत्येव इति भावः। इत्यादि इत्युक्तं खलु। कथयति खले अवं खले बुसम् इति सप्तम्याः अलुक् इत्यादिग्राह्यम्। अत्र सप्तम्याः अलुक् इत्यादिकम् अपि अत्र अन्येषु उदाहरणेषु निपातितं वर्तते। अत्र तु द्वित्राणि एव उदाहरणानि चर्चितानि। तत्रापि विशिष्य मूले तु उदाहरणद्वयमेव उक्तम् अथवा चर्चितम्। इतोपि विस्तरेण अस्माभिः तदुदाहरणे किं किं निपातितं दृश्यते तदर्थं गणपाठे विद्यमानम् एकैकमपि शब्दमादाय चिन्तनं कर्तव्यं भवति। सम्यक्। इति कश्चन विशेषः अत्र उच्यते। अग्रिमं सूत्रम् अधुना वयं प्रविशामः। सूत्रं वर्तते पारे मध्ये षष्ठ्या वा इति। तत्र पारे इति लुप्तप्रथमान्तं पदं भवति। पारे मध्ये तत्र कथयिष्यते। मूलेपि अनयोः विषये कथयिष्यते। मध्ये इत्यपि लुप्तप्रथमान्तमेव वर्तते। षष्ठ्या इति तु तृतीया विभक्तेः एकवचनान्तं रूपं वर्तते। वा इति अव्ययपदं भवति। सम्यक्। ततः उच्यते अग्रे व्याख्यात्र
आम् अस्तु, व्याख्यातुः अपि पश्यामः किं किम् अनुवर्तते इति चेत् सुभामन्त्रितपराङ्गोत्सर इत्यतः सुप् सः सुप समासः प्राकडारासमासः इत्यतः अव्ययीभावश्च अव्ययीभावः इति च अधिकारसूत्रमत्र लभ्यते। अधुना व्याख्यातारं पश्यामः। पारे मध्ये इति न सप्तम्यन्तयोर्ग्रहणम्। नाम अत्र सप्तम्यन्तयोः ग्रहणं नास्ति। क्व पारे मध्ये इत्यत्र किन्तु पारमध्यशब्दयोः एव इत्यत आह। नाम पारमध्यशब्दौ एव अत्र वर्तेते। किमाह? पारमध्यशब्दौ इति मूले अवलोकने पारमध्यशब्दौ षष्ठ्यन्तेन सह वा समस्येते इति। समस्येते व्याख्याता कथयति अव्ययीभावसंज्ञकौ च इत्यपि बोध्यं। नाम अनयोः अव्ययीभावसंज्ञा अपि भवति इत्युच्यते। अग्रे कथयति ननु पारमध्यशब्दयोः अकारान्तयोः ग्रहणे कथम् एकारनिर्देशः इत्यत आह। नाम एकारनिर्देशः कथं भवति इति कथयति एदन्तत्वं चेति मूले अवलोक्यताम्। एदन्तत्वं च अनयोः निपात्यते। नाम अनयोः एदन्तत्वम् अपि निपात्यते इति भावः। सम्यक्। अग्रे कश्चन विशेषः ननु विभाषा इत्यधिः कारादेव सिद्धे वाग्रहणं किमर्थं वा न वा? कुतः वाग्रहणं? विभाषा पठिता खलु? विभाषा महाविभाषा काचित् विभाषा पूर्वं पठिता खलु? तर्हि अत्र आगत्य पुनः वाग्रहणं कुतः? कथयति पक्षे षष्ठी तत्पुरुष इति। पक्षे षष्ठी तत्पुरुषः अव्ययीभावसमासोऽपि भवति, विग्रहवाक्यमपि भवति, स्वप्न अर्थात् स्वपदविग्रहोऽपि भवति, पक्षे षष्ठी तत्पुरुषसमासोऽपि भवति इति वाग्रहणसामर्थ्यात् अयमर्थः लभ्यते। कथयति वाग्रहणाभावे अयम् अव्ययीभावसमासः विशेषविहितत्वात् षष्ठीसमासं बाधेत। षष्ठीसमासस्य अत्र बाधं कुर्यात् इति भावः। एवं खलु? तदबाधार्थं तस्य अबाधार्थं वाग्रहणमिति भावः। तदर्थमत्र वाग्रहणं क्रियते इत्युच्यते। इत्यस्ति कश्चन विशेषः। ततः उदाहरणानि अधुना द्रष्टव्यानि सन्ति। पारे गङ्गात् आनय इति अव्ययीभावपक्षे रूपं वर्तते। पारे गङ्गात् इति रूपम् अस्ति खलु? कथयति गङ्गायाः पारात् इति विग्रहे अव्ययीभावसमासे सति सुब्लुकि पारशब्दस्य पूर्वनिपाते निपातनात् एत्वे नपुंसकह्रस्वत्वे पारे गङ्गशब्दात् समासात् पुनः पञ्चम्युत्पत्तिः। कथयति अव्ययादाप्सुपः इति नलुक् अदन्ततया नाव्ययीभावात् तोन्तपञ्चम्याः इति निषेधात् अपञ्चम्याः इति पर्युदासात् अम्भावश्च न इति भावः। सम्यक्। तर्हि अव्ययीभावपक्षे इदं रूपं भवति। किं? पारे गङ्गात् पञ्चम्यन्तमिदमुक्तं। नाम पठितां व्यवस्थामपि स्मारयितुम् एवं पञ्चम्यन्तं रूपम् अव्ययीभावस्थम् अत्र उक्तवान्। यद्यपि पारे गङ्गम् इति तु भवत्येव, नाव्ययीभावात् तोन्तु पञ्चम्याः इति तु अस्माभिः पूर्वं पठितमेव अस्ति। अतः सम्यक्। अग्रे गङ्गापारात् इति
एवं खलु। गङ्गापारात् इति षष्ठीसमासपक्षे तत्र किं कथयन् अस्ति पश्यामः, तदेव कथयति व्याख्या। षष्ठीसमासपक्षे ज्ञेयं नाम इदम् उदाहरणम्, एवं खलु। गङ्गायाः पारात् इति विग्रहः भवति खलु, अलौकिकविग्रहस्तु गङ्गाङ्गस्पार ङसि, एवं खलु। अव्ययीभावपक्षे एव एदन्तत्वं निपात्यते, नान्यथा। एवं मध्ये इति शब्दः पठितः खलु, तद्विषये उदाहरति। मध्ये गङ्गात् इति कथयति, पारे गङ्गात् इति वद्रूपं, सम्यक्। गङ्गामध्यात् कथयति, षष्ठीसमासे ज्ञेयं। षष्ठीसमासश्च अस्माभिः तत्पुरुषे पठिष्यते, एवं खलु। परन्तु सामान्यः परिचयस्तु अस्माकं स्यादेव। कथयति, पारे मध्ये इति सप्तम्यन्ते षष्ठ्या समस्येते इति व्याख्याने तु गङ्गायाः पारे मध्ये इति विग्रहे समासे सति तत्पुरुषे कृति बहुलं कश्चन विशिष्टः विचारः उच्यमानः अस्ति। किं कथयति, पुनः पठामि। पारे मध्ये इति सप्तम्यन्ते षष्ठ्या समस्येते इत्येवं रीत्या यदि सूत्रार्थः क्रियते तर्हि किं स्यात् इति कथयन् अस्ति। इति व्याख्याने तु गङ्गायाः पारे मध्ये इति विग्रहे समासे सति तत्पुरुषे कृति बहुलमिति बहुलग्रहणात् सप्तम्योः अलुकि नपुंसकह्रस्वत्वे समासात् पुनः उत्पन्नायाः सप्तम्याः अम्भावे पारे मध्यं पारे गङ्गम् इति सिद्धेः एकारनिर्देशः व्यर्थः स्यात्। अतः यत्र सप्तम्यर्थः न भवति तदर्थम् एकारनिपातनम् इति भाष्ये स्पष्टम्। एतत्सूचना एव पञ्चम्यन्तोदाहरणमिति बोध्यम्, एवं खलु। इति विशेषः उदाहरणसूचने, उदाहरणकथनेऽपि कश्चन विशेषः वर्तते इति विषयः अत्र उक्तः। सम्यक्। अग्रे कथयति, ननु यदि वाग्ग्रहणम् इह पक्षे षष्ठीसमासप्राप्त्यर्थमेव स्यात् तर्हि गङ्गायाः मध्यात् इति वाक्यं न स्यात् इत्यतः। नाम तर्हि तद्वाक्यमपि कुतः स्यात् इति चेत् तथा नास्ति। वाग्ग्रहणस्य प्रयोजनमस्ति एव। महाविभाषया वाक्यमपि कथयति, विभाषा इत्यधिकृता महाविभाषा, महती काचित् विभाषा वर्तते, एवं खलु। अतः पक्षे वाक्यमपि भवति। गङ्गायाः पारात् गङ्गायाः मध्यात् इत्यपि भवति इति भावः। कथयति कञ्चन विशेषमग्रे, सर्वेषु समासविधिषु प्रायेण तस्याः अनुवृत्तेः महत्त्वं बोध्यं। नाम कुतः महाविभाषा, यतोहि सर्वेषु समासविधिषु एषा प्रवर्तते। का विभाषा इति भावः। कथयति, अग्रे कश्चन विचारः उच्यमानः वर्तते, मूलेनोक्तः परन्तु उद्ग्रन्थस्थः कश्चन विचारः उच्यमानः वर्तते। कथयति, ननु अव्ययीभावसमासस्य षष्ठीसमासापवादत्वे अपि तस्य महाविभाषया वैकल्पिकत्वात्, अव्ययीभावसमासस्य षष्ठीसमासापवादत्वेपि तस्य महाविभाषया वैकल्पिकत्वात् तदभावपक्षे उत्सर्गतः षष्ठी तत्पुरुषः प्रवर्तते एव। तस्यापि षष्ठीसमासस्य विभाषाधिकारस्थत्वेन वैकल्पिकत्वात् तदभावपक्षे वाक्यमपि सिद्ध्यत्येव। तस्मादिह सूत्रे वाग्ग्रहणं व्यर्थमेव इति चेत् उच्यते, पूर्वपक्षः एषः समाधानमुच्यते। यत्र उपसर्गापवादौ महाविभाषया विकल्पितौ तत्र अपवादेन मुक्ते पुनरुत्सर्गो न प्रवर्तते इति ज्ञापनार्थम् इह वाग्ग्रहणम्। तेन पूर्वं कार्यस्य इत्यत्र एकदेशीयसमासेन मुक्ते षष्ठीसमासो न भवति। दक्षस्य अपत्यं दाक्षिः इत्यत्र अतः इयां मुक्ते तस्यापत्यमित्यण न भवति, किन्तु वाक्यमेवेति भाष्ये स्पष्टं। नाम युक्त्या प्रकृते सूत्रे वाग्ग्रहणस्य पारे मध्ये षष्ठ्या वा इत्यत्र वाग्ग्रहणस्य प्रयोजनं तत्र विस्तरेण कथितं वर्तते।
एवं खलु इति अस्ति अत्र कश्चन विशेषः। सम्यक्। ततः अग्रिमं सूत्रम् अत्र अस्माभिः पठनीयं वर्तते। पारे मध्ये षष्ठ्या वा इति सूत्रस्थः विशेषस्तु सम्पन्नः। सूत्रमस्ति संख्यावंश्येन इति। तत्र संख्या इति प्रथमं पदं प्रथमान्तं भवति। वंश्येन इति तृतीया विभक्तेः एकवचनान्तं भवति। वंशे भवः वंश्यः इति कदाचित् उच्येत अग्रे। एवं खलु तत्र किं किम् अत्र अनुवर्तते इति द्रष्टव्यम्। तदेव सुप् नाम सुवामन्त्रित प्राङ्वत्सरित्यतः सुप् सः सुपः प्राक्कडारात् समासः इत्यतः समासः अव्ययीभावः इति अधिकारः पुनः विभाषा इत्यपि अधिकारः अत्र लभ्यते। नाम महाविभाषा अपि अत्र सम्बध्यते इति भावः। सम्यक्। ततः व्याख्यात्र उच्यते वंशो द्विधेति। नाम सूत्रार्थः समासविधः एकस्य अस्य सूत्रस्य अर्थः वक्तव्यः, परन्तु तस्मादपि पूर्वं नाम सूत्रार्थः कथ्येत इत्यतः पूर्वमेव अत्र अस्माभिः अपेक्षितानां शब्दानाम् अर्थविषये चिन्ता क्रियमाणा वर्तते। कथयति वंशो द्विधेति, मूले उक्तं खलु वंशो द्विधा द्विधति इति व्याख्यायां जातमस्ति, दोषः जातः अस्ति। भवन्तः तत्र एकारं स्थापयन्तु, द्विधेति इति। वंशः द्विधा भवति। कथयति वंशः सन्ततिः, व्याख्याता कथयति सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ वंशोऽन्ववायः सन्तानः इत्यमरः। नाम कोशप्रामाण्यं तत्र वंशशब्दस्य अर्थार्थं नाम अर्थनिमित्तम् अत्र क्रियते। विद्यया जन्मनेति मूले उक्तं खलु वंशो द्विधा विद्यया जन्मना च। विद्यावंशः एकः भवति, जन्मवंशः च अपरः एकः भवति। कथयति तत्र जन्मना वंशः पुत्रादिपरम्परेति प्रसिद्धमेव। विद्यया तु वंशः गुरुपरम्परा। एवं किल। यस्मात् धर्मान् आचिनोति सः आचार्यः तस्मै न दुह्येत् कदाचन। स हि विद्यातः तञ्जनयति। विद्यातः तञ्जनयति, विद्या इति स्यात्। तच्छ्रेष्ठं जन्म शरीरमेव माता पितरौ जनयतः इत्यादि आपस्तम्भस्मरणात् आपस्तम्भसूत्रे इत्थं रीत्या विवरणं लभ्यते। एतेन विवरणेन वंशशब्दस्य अस्माभिः इतोपि अर्थस्पष्टता कर्तुं शक्या इति भावः। कथयति तत्र भवो वंश्यः इति दिगादित्वाद्यत् मूले उक्तं खलु तत्र भवः वंश्यः। नाम क्व भवः, वंशे भवः वंश्यः इत्यस्ति।
अतः वंश इति शब्दात् यत् भवति षकारोत्तरवर्ती यः अकारः तस्य लोपः भवति वंशे य वंश्य इति जायते। वा समस्यते इति इत्यस्ति। सम्यक् सूत्रार्थः दृष्टते। तद्वाचिना सह नाम वंश्यवाचकः यः शब्दः, वंशे भवः वंश्यः, तद्वंश्यवाचकः यः शब्दः वर्तते तेन सह संख्या वा समस्यते। व्याख्याता कथयति सः अव्ययीभावः इत्यपि बोध्यं, सः अव्ययीभावोऽपि भवति इति भावः। अस्तु, इदानीं तत्र उदाहरणं द्रष्टव्यं। द्वौ मुनिवंश्यौ द्विमुनिव्याकरणस्य कथयति द्वौ मुनिवंश्यौ विग्रहोऽयं नाम अयं विग्रहः वर्तते, लौकिकविग्रहः वर्तते अथवा स्वपदविग्रहः वर्तते। कथयति मुनिशब्दः विद्यावंशवाचीति सूचनाय वंश्यौ इत्युक्तम्। द्विमुनिव्याकरणस्य इति यथा पाणिनिः कात्यायनश्च, एवमेव त्रिमुनिः इत्यपि भवितुम् अर्हति। कथयति द्वौ च तौ मुनी च इति विग्रहे विशेषणं विशेषेण बहुलमिति कर्मधारयं बाधित्वा अव्ययीभावः नाम कर्मधारयस्य प्राप्तिः आसीत्, परन्तु प्रकृते विशिष्टार्थे गम्यमाने विशेषविधानसामर्थ्यात् प्रकृते अव्ययीभावसमास एव भवति इति भावः। अग्रे कथयति अव्ययत्वात् सुबुलुक्, अतः द्विमुनि यतः अधिहरि इति खलु साधितं, तद्वत् अत्रापि द्विमुनि इति भवति। कथयति व्याकरणविद्यायाः प्रवर्तकौ द्वौ मुनी पाणिनिकात्यायनौ इत्यर्थः। सम्यक्, एवमेव अग्रे उदाहृतं। त्रिमुनि इति व्याख्याता कथयति त्रयो मुनयः पाणिनिकात्यायनपतञ्जलयः इति विग्रहः। सम्यक् इत्यस्ति। अग्रे उच्यते नन्वेवं त्रिमुनिव्याकरणमिति सामानाधिकरण्य अनुपपत्तिः इत्यतः प्रयोगः श्रूयते। किं त्रिमुनिव्याकरणम् इदं व्याकरणं त्रिमुनि वर्तते, द्विमुनिव्याकरणम् इदं व्याकरणं द्विमुनि वर्तते। एवं रीत्या व्याकरणं त्रिमुनि इत्यनयोः सामानाधिकरण्यं तर्हि कथं वा न वा? द्विमुनिव्याकरणस्य इति अस्तु, परन्तु द्विमुनिव्याकरणम् इति कथम्? एकविंशतिभारद्वाजम् इति च कथम्? अतः कथयति विद्या तद्वतामिति मूले अवलोकने विद्या तद्वताम् अभेदविवक्षायां त्रिमुनिव्याकरणम्। कथयति यद्यपि बहुव्रीहिणाप्येतत् सिद्धं तथापि विभक्त्यन्तरेषु रूपभेदः इत्याहुः। एवं खलु? अतः त्रिमुनिव्याकरणमिति प्रयोगोऽपि सिद्ध्यति इति विषयः खलु। विद्या तदवताम् अभेदविवक्षया इत्युच्यते। विद्या तद्वतां तद्वन्तः नाम विद्यावन्तः ये वर्तन्ते, अपि च विद्या या वर्तते, तयोः अभेदविवक्षया अयमपि प्रयोगः तत्र सिद्ध्यति इति भावः। एवमस्ति खलु। नाम त्रिमुनिव्याकरणं नाम त्रिभ्यः मुनिभ्यः अभिन्नम् इदं व्याकरणं वर्तते इति भावः। तत्र
व्याकरणविद्या या वर्तते मुनयः च ये वर्तन्ते तयोः मिथः अथवा तेषु मिथः अभेदविवक्षया इत्थं प्रयोगाः क्रियन्ते। नाम इदं व्याकरणं त्रिमुनिव्याकरणं वर्तते इति। इत्यपि कश्चन ईषद् अर्थगतः भेदः अपि भवति। त्रिभ्यः मुनिभ्यः अभिन्नम् इदं व्याकरणं वर्तते इति। अथ जन्मना वंशमुदाहरति। एतावता वाचकत्वेन एव अव्ययीभावसमासस्य उदाहरणं प्रदत्तम्। तर्हि जन्मना किम् उदाहृतमिति चेत् एकविंशतिभारद्वाजम् इति। एवं खलु कथयति एकविंशतिः भरद्वाजाः इति कर्मधारयं बाधित्वा अव्ययीभावः अत्र भवति इति भावः। एकविंशतिभारद्वाजम् इति। एकविंशतिभारद्वाजम् इति। एकविंशतिः भारद्वाजाः इति विग्रहवाक्यं भवति। कथयति तत्र विग्रहवाक्य भरद्वाजशब्दात् बिदादित्वात् ऐ तद्धितेषु पठिष्यते। गोत्रापत्यादिषु अर्थेषु भवति, अग्रे पठिष्यते। ञञौश्चिति लुक् समासे तु उपगादिभ्योऽन्यतरस्यामद्वन्द्व इति लुगभावः खलु। तृतीया सप्तम्योर्बहुमिति सूत्रे एकविंशतिभारद्वाजम् इति प्रयोगदर्शनेन उपकादिषु भारद्वाजशब्दस्य पाठानुमानात् एवं खलु। तदिदं नाम तद्धितगतम् अपि विशेषम् अत्र उक्तवान् व्याख्याता। तत्सर्वं वयं विस्तरेण अग्रे पठिष्यामः। सम्यक्। नदीभिश्च इत्यस्ति अग्रे। नदीभिः इति तृतीया विभक्तेः एकवचनान्तं नैव बहुवचनान्तं पदं भवति। च इति तु अव्ययपदं भवति। तत्र सुभावन्त्रिते पराङ्गवत्स्वर इत्यतः सुपु सह सुपा समासः अव्ययीभावः। संख्यावंशेन इत्यतः संख्या तद्वक्ष्यते सूत्रार्थकरणसमये। अपि च महाविभाषा अर्थात् विभाषा इति च अनुवर्तते। तत्र मूले उच्यते नदीभिः सह संख्या प्राग्वत् एवं खलु। प्राग्वत् इति कथयति नदीभिः संख्या व्याख्याता कथयति नदीभिः संख्या समस्यते सः अव्ययीभावः इत्यर्थः। नदीभिः नाम नदीवाचकैः शब्दैः सह अथवा नदीवाचकेन शब्देन सह तत्र संख्या समस्यते अथवा संख्या नदीवाचकेन शब्देन सह समस्यते सः अव्ययीभावसमासो भवति इति भावः। ततः वार्तिकमत्र वर्तते। किं समाहारे च अयमिष्यते समाहारे च अयमिष्यते कथयति वार्तिकं चकारः एवार्थे चकारः प्रयुक्तः वर्तते। नाम समाहारे एव अयमिष्यते। भाष्ये चकारविहीनस्यैव पाठात् समाहारे अयमिष्यते इति भाष्ये वर्तते इति भावः। सप्तगङ्गम् उदाहरणमस्ति। सप्तानां गङ्गानां समाहारः इति विग्रहे तद्धितार्थोत्तरपदसमाहारे चेति द्विगुसमासं बाधित्वा अव्ययीभावसमासः। बहवः अत्र भ्रमं प्राप्नुवन्ति विशिष्य परीक्षासु। सप्तगङ्गं सप्तानां गङ्गानां समाहारः इति समाहार तत्पुरुषः स्यात् वा इति विचिन्त्य किमपि तत्र असङ्गतं प्रतिपादयन्ति। वस्तुतः अत्र अव्ययीभावसमासः वर्तते। विशेषविधानसामर्थ्यात् तद्धितार्थोत्तरपदसमाहारे च इति द्विगुसमासस्य अपि अत्र बाधो भवति। द्विगुसमासः अत्र नास्ति। द्विगुसमासः यदि स्यात् तर्हि तु तदेव अकारान्तोत्तरपदो द्विगुस्त्रियामिष्टः इत्यस्य प्रवृत्त्या तर्हि
सप्तगङ्गी इति अनिष्टं किमपि रूपं भवति स्म। परन्तु सप्तगङ्गं द्वियमुनम् इत्येव रूपम् अपेक्षितं। सम्यक्। अग्रे उच्यते द्वियमुनं कथयति द्वयोः यमुनयोः समाहारः इति विग्रहः। अत्र नदीशब्देन नदीशब्दविशेषस्य नदीवाचकानां च ग्रहणम् इति संख्यासंज्ञासूत्रभाष्ये स्पष्टं। तेन पञ्चनदं सप्तगोदावरम् इत्यादि सिद्ध्यति। पञ्चनदं पञ्जाबक्षेत्रस्य पञ्जाबराज्यस्य संस्कृतं नाम भवति किं पञ्चनदम्। एवमेव सप्तगोदावरम् इत्यपि वर्तते इति सैद्धान्तिकः कश्चन विशेषः अयमपि अत्र भवति। सम्यक्। ततः अग्रिमः प्रकृते अस्माभिः अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। तच्च वर्तते एवम् अन्यपदार्थे च समुज्ञायाम् इति। सम्यक्। इदं सूत्रम् अन्तिमं सूत्रं भवति तत्र अव्ययीभावप्रकरणस्थम्। इतः परम् अव्ययीभावसम्बद्धानि समासान्तप्रत्ययविधायकानि सूत्राणि अस्माभिः पठिष्यन्ते। सम्यक्। अन्यपदार्थे एवं खलु सप्तमी विभक्तेः एकवचनान्तमिदं पदं भवति। च इति अव्ययपदं भवति। समुज्ञायाम् इति च सप्तम्यन्तं पदं भवति। सम्यक्। तत्र कथयति संख्या इति निवृत्तं नदीभिः इति अनुवर्तते। किञ्च सुपु सह सुपा समासः अव्ययीभावः नदी अव्ययीभावः इति इमानि अपि पदानि अनुवर्तन्ते। सम्यक्। तदाह सुबन्तं नदीभिः इति। सुबन्तं नदीभिः सह समस्यते इत्युच्यते। सूत्रार्थः एवं नास्ति, समग्रः सूत्रार्थः मूले द्रष्टव्यः। अन्यपदार्थे विद्यमानं सुबन्तं नदीभिः सह समस्यते। अस्तु, अन्यपदार्थव्यवस्था बहुव्रीहि समासे भवति। तद्वत् ईषदत्रापि अन्यपदार्थः गृहीतः भवति, परन्तु विशेषः एषः यत् अव्ययीभावसमासः अत्र भवति इति भावः। एवं खलु। कथयति सः अव्ययीभावः इत्यपि बोध्यं। नाम समस्यते सः अव्ययीभावः, नाम अव्ययीभावसमासः भवति इति। अन्यपदार्थे विद्यमानं सुबन्तं नदीभिः सह समस्यते। संज्ञायां नाम संज्ञाविशेषः तत्र गम्यमानः स्यात्, परन्तु तत्र सः अव्ययीभावसमासोऽपि भवति इति भावः। अग्रे व्याख्याता कथयति संज्ञा अनवगमादिति। मूले कथयति विभाषाधिकारे अपि वाक्येन संज्ञा अनवगमात् इह नित्यसमासः। महाविभाषाधिकारः अस्ति चेदपि वाक्येन संज्ञायाः अवगमनं न भवति। संज्ञा तु कस्यचित् एकपदत्वेन एव खलु व्यवह्रियते, वा न वा? अतः इह नित्यसमासः, अत्र नित्यसमासः एव एषः वर्तते। सम्यक्। अत्र इतोपि व्याख्या अत्र किं किं वक्ष्यते तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठस्तु तावत् अस्माभिः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अव्ययीभावसमासप्रकरणस्यास्य अस्माकं क्रमे सप्तमः एषः पाठः सम्पन्नतां गतः।
अग्रिमे पाठे पुनः मिलामः। सर्वेभ्यः श्रोतृभ्यः नमो नमः तत्र भवद्भ्यः।